सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि शक्यमशक्यं गङ्गे भगवति समय स्वाहा ॐ तिष्ठपुरुषिकिञ्जवेशि भयमे सम्पतितं यदि